अस्य श्रीललितात्रिशतीस्तोत्रमहामन्त्रस्य भगवान् हयग्रीव ऋषिः, अनुष्टुप् छन्दः, श्रीललिता महात्रिपुरसुन्दरी देवता, ऐं बीजं, सौ शक्तिः, क्लीं कीलकं, श्रीललिता महात्रिपुरसुन्दरी प्रसाद सिद्धिद्वारा जपे विनियोगः। ध्यानम्। अतिमधुरचापहस्ता अपरिमितमोदभाणसौभाग्यम् अरुण अतिशयकरुण अभिनवकुलसुन्दरीं वन्दे। श्रीहयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषग्नि करुणामृतसागर कदम्बकाननावास कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकपाङ्गवीक्षणा कर्पूरवीडिसौरभ्य कल्लोलितकगुप्तट कलिदोषहरा कञ्जलोचना कम्रविग्रह कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा एकाक्षर्या एकानेकाक्षराकृति एतत्ततित्या निर्देश्य एकानन्दाचिदाकृति एवम् इत्यागमाबोध्य एका भक्तिमदार्चिता एकाग्रचित्तनिर्ध्यात एषाणरहिता धृता येना सुगन्धिचिकुरा येन कूडविनाशिनी एकभोगा एकरसा एकैश्वर्यप्रदायिनी एकान्तपत्रसाम्राज्यप्रदा एकान्तपूजिता एदमानप्रभा एजदानैकजगदीश्वरी एकवीरादिसंसेव्या एका प्रभवशालिनी। ईकाररूपा ईशित्री ईप्सितार्थप्रदायिनी ईदृगित्या विनिर्देश ईश्वरत्वविदायिनी ईशानादिब्रह्ममयी ईसिद्वाद्यष्टसिद्धिदा ईक्षित्री ईक्षणसृष्टाण्डकोट्य ईश्वरवल्लभा ईडिता ईश्वरार्धाङ्गशरीर ईशादिदेवता ईश्वरप्रेरणकरी ईशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलय ईदिबाधा विनाशिनी ईहा विरहिता ईशशक्ति ईषत्स्मितानना लकाररूपा ललिता लक्ष्मीवाणी निषेविता लाखिणी ललनारूपा लसद्दाडिमपाटला ललन्तिकालसद्बाला ललाडनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्याण्डनायिका लक्ष्यार्था लक्षणागम्य लब्धकामलतातनो ललामराजदळिका लम्बमुक्ता लताञ्चिता लम्बोदरप्रसालभ्या लज्जाड्यालयवर्जिता। ह्रींकाररूपा ह्रींकारनिलया ह्रीं पदप्रिया ह्रींकारबीजा ह्रींकारमन्त्र ह्रींकारलक्षण ह्रींकारजपसुप्रीता ह्रीं मति ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिदा ह्रींकारवाच्या ह्रींकारपूज्या ह्रींकारपीडिका ह्रींकारवेद्या ह्रींकारचिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृत्पूजिता हरिनेक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्घ्रि हयमेधसमर्चिता हर्यक्षवाहना हंसवाहना हतदानव हत्यादिपापशमनी हरिदस्वातिसेवित हस्तिकुम्भोत्तुङ्गकुच हस्तिकृत्तिप्रियङ्गना हरिद्रकुङ्कुमाधिग्धा हर्यस्वाध्यामरार्चिता हरिकेशसखी हातिविद्या मदालसा। सकाररूप सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातना सर्वाणवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यधात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्व अवगुणवर्जिता सर्वारुणा सर्वमाता सर्वभूषणभूषिता। ककारार्ता कालहन्त्री कामेशी कामितार्थदा कामसञ्जीविनी कल्या कठिनस्तनमण्डला करभोरुकलानादमुख्या कचचिताम्बुदा कटाक्षस्यन्ति करुणा कपाली प्राणनायिका कारुण्यविग्रह कान्ता कान्तिदूतजपावळी कलालाप कम्बुकण्ठी करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता। हकारार्ता हंसगति हाटकाभरणोज्ज्वला हार हारि कुचभोग हाकिनी हल्यवर्जिता हरित्पति समाराध्या हठात्कारा हतासुरा हर्षप्रदा हविर्भोक्त्री हर्षसन्तमसापः हल्ली हालास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी हानोपादन निर्मुक्ता हर्षिणी हरिसोदरी हा हा हु हु मुखस्तुत्या हानिवृद्धिविवर्जिता हय्यङ्गवीन हृदया हरिकोपरुणांशुक। लकारार्ता लता पूज्या लयस्थित्युद्भवेश्वरी लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्गेतराज्ञलावण्यशालिनी लघुसिद्धिता लाक्षारस सवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतर लब्धशक्ति सुलभलाङ्गलायुधा लग्नचामरहस्ता श्री शारदा परिवीजिता लज्जापदा समाराध्य लम्पटालकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नदी। ह्रीं कारिणी ह्रीं कारादि ह्रीं मध्या ह्रीं शिखामणि ह्रीं कारकुण्डाग्निशिखा ह्रीं कार शशिचन्द्रिका ह्रीं कार भास्कररुचि ह्रीं कारम्बोधसञ्चला ह्रीं कारकन्दाङ्कुरिका ह्रीं कारैकपरायणा ह्रीं कारदीर्घिका हंसी ह्रीं कारोध्यानकेकिनी ह्रीं कारारण्यहरिणी ह्रीं कारवालवल्लरी ह्रीं कारपञ्जरसुखी ह्रीं काराङ्गनदीपिका ह्रीं कारकन्दरसिंही ह्रीं काराम्भोजभृङ्गिका ह्रीं कारसुमनो माध्वी ह्रीं कारतरुमञ्जरी। सकाराख्या सामरसा सकलागम संस्थिता सर्ववेदान्त तात्पर्य भूमि सदा सदाश्रय सकला सच्चिदानन्दा साध्वी सद्गतिदायिनी सनकादिमुनिध्येया सदा शिवकुटुम्बिनी सकलातिष्ठानरूपा सत्त्वरूपा समाकृति सर्वप्रपञ्चनिर्मात्री समानादिकवर्जिता सर्वोत्तुङ्गसङ्गहीन सद्गुणा सकलेष्टद। ककारिणी काव्यलोल कामेश्वर मनोहरी कामेश्वर प्राणनाडी कामेशोत्सङ्गवासिनी कामेश्वरालिङ्गिताङ्गी कामेश्वर सुखप्रदा कामेश्वर प्रणयिनी कामेश्वर विलासिनी कामेश्वर तपःसिद्धि कामेश्वर मनप्रिया कामेश्वर प्राणनाथ कामेश्वर विमोहिनी कामेश्वर ब्रह्मविद्या कामेश्वर गृहेश्वरी कामेश्वर आह्लादकरी कामेश्वर महेश्वरी कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा। लकारिणी लब्धरूपा लब्धादिलब्धवाञ्छिता लब्धपापमनो दूर लब्धाहङ्कारदुर्गम लब्धशक्ति लब्धदेह लब्धैश्वर्यसमुन्नति लब्धवृद्धि लब्धलीला लब्धयौवनशालिनी लब्धदिशया सर्वाङ्गसौन्दर्य लब्धविभ्रमा लब्धराग लब्धगति लब्धनानागमस्थिति लब्धभोग लब्धशुक लब्धहर्षाविपूरिता ह्रींकारमूर्ति ह्रींकार शृङ्गकपोदिका ह्रींकार दुग्धाब्धिसुता ह्रींकार कमलेन्दिरा ह्रींकार मणिदीपार्चि। ह्रींकारतरुसारिका ह्रींकारपीठकमणि ह्रींकारदर्शबिम्बिद ह्रींकारकोशासिलता ह्रींकारस्तननर्तकी ह्रींकारशुक्तिका मुक्तामणि ह्रींकारबोधिता ह्रींकारमय सौवर्णस्तम्भविद्रुमपुत्रिका ह्रींकारवेदोपनिषद् ह्रींकारद्वारदक्षिण ह्रींकारनन्दन राम नवकल्पकवल्लरी ह्रींकार हिमवद्गङ्गा ह्रींकारार्णवकौस्तुभा ह्रींकारमन्त्रसर्वस्व ह्रींकारपरसौख्यद श्रीमद्राजराजेश्वरी श्रीललिता महात्रिपुरसुन्दरी देवता। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललिता त्रिशती स्तोत्रं सम्पूर्णम्। श्रीललिता त्रिशती उत्तरपीठिका। इत्येवं ते मया ख्यातं देव्या नाम शतत्रयं रहस्यादिरहस्यद्वात् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्ति अक्षराणि नामानि कामेश कथितानि च उभय अक्षरनामानि शुभाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्रं येस्तस्य सदृशं किमु नानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेत् नात्र संशयः।